सङ्कष्टहरणं गणेशाष्टकम्। श्रीगणेशाय नमः। ॐ अस्य श्रीसङ्कष्टहरणस्तोत्रमन्त्रस्य श्रीमहागणपतिर्देवता सङ्कष्टहरणार्थ जपे विनियोगः। ॐ ॐ ओङ्काररूपं त्रयमिति च परं यत्स्वरूपं तुरीयम् ओङ्काररूपं हिमकररुचिरं त्रयगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गङ्गं गङ्गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरम्बिबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिना ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्योष्टो प्रसिद्धा दशदिशि विदिता वा ध्वजालयः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यमूर्धकानां स्तुतियुतिविलसद् गीतवादित्रनाद्यः राजानस्तस्य भृत्वा इव युवतिकुलं दासवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका पुत्रः पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। ॐ ॐ ओङ्काररूपं त्रयमिति च परं यत्स्वरूपं तुरीयम् ओङ्काररूपं हिमकररुचिरं त्रयगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गङ्गं गङ्गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरम्बिबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिना ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं। यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं शिरसि च विलसत् सर्पयज्ञोपवीतम्। स्वाहा हुं फट् नमोऽन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्रं। मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च। धर्माद्योष्टो प्रसिद्धा दश दिशि विदिता वा ध्वजालयः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यमूर्धकानां स्तुतियुतिविलसद् गीतवादित्रनाद्यः। राजानस्तस्य भृत्वा इव युवतिकुलं दासवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका। पुत्रः पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो। यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। ॐ ॐ ओङ्काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयम्। ओङ्काररूपं हिमकररुचिरं त्रैगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं। योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं। गङ्गं गङ्गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे। क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले। दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं। धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां। क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं। ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं। श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरं बिबिम्बं। लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां। शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिना ध्यानगम्यं। डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं। यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं शिरसि च विलसत् सर्पयज्ञोपवीतम्। स्वाहा हुं फट् नमोऽन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्रं। मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च। धर्माद्योष्टो प्रसिद्धा दश दिशि विदिता वा ध्वजालयः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यमूर्धकानां स्तुतियुतिविलसद् गीतवादित्रनाद्यः। राजानस्तस्य भृत्वा इव युवतिकुलं दासवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका। पुत्रः पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो। यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। ॐ ॐ ओङ्काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयम्। ओङ्काररूपं हिमकररुचिरं त्रैगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं। योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गङ्गं गङ्गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे। क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले। दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं। धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां। क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं। ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं। श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरम्बिबिम्बं। लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां। शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिना ध्यानगम्यं। डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं। यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं। ध्येयं सूर्यस्य बिम्बं शिरसि च विलसत् सर्पयज्ञोपवीतं। स्वाहा हुं फट् नमोऽन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं। मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं। यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्त्रं। मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे। अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च। धर्माद्योष्टो प्रसिद्धा दशदिशि विदिता वा ध्वजालयः कपालं। तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै। नैवेद्यमूर्धकानां स्तुतियुतिविलसद् गीतवादित्रनाद्यः। राजानस्तस्य भृत्वा इव युवतिकुलं दासवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका। पुत्रः पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो। यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। ॐ ॐ ओङ्काररूपं त्रयमिति च परं यत्स्वरूपं तुरीयम्। ओङ्काररूपं हिमकररुचिरं त्रैगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं। योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं। गङ्गं गङ्गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे। क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले। दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं। धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां। क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं। ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं। श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरम्बिबिम्बं। लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां। शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिना ध्यानगम्यं। डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं। यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं। ध्येयं सूर्यस्य बिम्बं शिरसि च विलसत् सर्पयज्ञोपवीतं। स्वाहा हुं फट् नमोऽन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं। मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं। यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्त्रं। मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्योष्टो प्रसिद्धा दश दिशि विदिता वा ध्वजालयः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यमूर्धकानां स्तुतियुतिविलसद गीतवादित्रनाद्यः राजानस्तस्य भृत्वा इव युवतिकुलं दासवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। ॐ ॐ ओङ्काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयम् ओङ्काररूपं हिमकररुचिरं त्रैगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गङ्गं गङ्गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरम्बिबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिना ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्त्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्योष्टो प्रसिद्धा दश दिशि विदिता वा ध्वजालयः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यमूर्धकानां स्तुतियुतिविलसद गीतवादित्रनाद्यः राजानस्तस्य भृत्वा इव युवतिकुलं दासवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। ॐ ॐ ओङ्काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयम् ओङ्काररूपं हिमकररुचिरं त्रैगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गङ्गं गङ्गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां। क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरम्बिबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिना ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्त्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्योष्टो प्रसिद्धा दशदिशि विदिता वा ध्वजालयः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यमूर्धकानां स्तुतियुतिविलसद् गीतवादित्रनाद्यः राजानस्तस्य भृत्वा इव युवतिकुलं दासवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। ॐ ॐ ओङ्काररूपं त्रयमिति च परं यत्स्वरूपं तुरीयम् ओङ्काररूपं हिमकररुचिरं त्रैगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरम्बिबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिना ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्त्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्योष्टो प्रसिद्धा दशदिशि विदिता वा ध्वजालयः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यमूर्धकानां स्तुतियुतिविलसद् गीतवादित्रनाद्यः राजानस्तस्य भृत्वा इव युवतिकुलं। दासवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका। पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो। यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। ॐ ॐ ओङ्काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयम्। ओङ्काररूपं हिमकररुचिरं त्रैगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं। योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं। गङ्गं गङ्गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे। क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले। दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं। धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां। क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं। ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं। श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरम्बिबिम्बं। लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां। शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिना ध्यानगम्यं। डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं। यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं। ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलसत् सर्पयज्ञोपवीतं। स्वाहा हुं फट् नमोऽन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं। मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं। यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्त्रं। मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे। अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च। धर्माद्योष्टो प्रसिद्धा दशदिशि विदिता वा ध्वजालयः कपालं। तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै। नैवेद्यमूर्धकानां स्तुतियुतिविलसद् गीतवादित्रनाद्यः। राजानस्तस्य भृत्वा इव युवतिकुलं दासवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका। पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो। यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। ॐ ॐ ओङ्काररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयम्। ओङ्काररूपं हिमकररुचिरं त्रैगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं। योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं। गङ्गं गङ्गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे। क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले। दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं। धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां। क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं। ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं। श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरम्बिबिम्बं। लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां। शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिना ध्यानगम्यं। डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं। यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च। हुं हुं हिमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं शिरसि च विलसत् सर्पयज्ञोपवीतं। स्वाहा हुं फट् नमोऽन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्योष्टो प्रसिद्धा दश दिशि विदिता वा ध्वजालयः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यमूर्धकानां स्तुतियुतिविलसद् गीतवादित्रनाद्यः राजानस्तस्य भृत्वा इव युवतिकुलं दासवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। ॐ ॐ ओङ्काररूपं त्रयमिति च परं यत्स्वरूपं तुरीयम् ओङ्काररूपं हिमकररुचिरं त्रैगुणातीतनीलं कलयति मनसस्तेजसिन्दूरमूर्तिं योगीन्द्रब्रह्मरेन्द्रः सकलगुणमयं श्रीहरेन्द्रेण सङ्गं गङ्गं गङ्गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजत निजभुजे दक्षिणे न्यस्तशुण्डे क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्रुवन्तं दिगन्तां क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं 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 कालपिङ्गं सकलमुनिवरं ध्येयमुण्डं च शुण्डं श्रीं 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 त्रयन्तं निखिलनिधिकुलं नौमि हेरम्बिबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीलां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनाध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो ब्रह्ममभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं शिरसि च विलसत् सर्पयज्ञोपवीतं। स्वाहा हुं फट् नमोऽन्तष्ठ ठठठः सहिते पल्लवै सेव्यमानं मन्त्राणां सप्तकोटि प्रगुणितमहिमा धारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वशुद्धरेखा वसुदलकमलं वा स्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टशक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्योष्टो प्रसिद्धा दश दिशि विदिता वा ध्वजालयः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यमूर्धकानां स्तुतियुतिविलसद् गीतवादित्रनाद्यः राजानस्तस्य भृत्वा इव युवतिकुलं दासवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्करः सर्वलोका पुत्रः पवित्रा रणभुवि विजये द्यूतवादेऽपि वीरो यस्येषु विघ्नराजो निवसि हृदये भक्तिभाग्यस्य रुद्रः। इति सङ्कष्टहरणं गणेशाष्टकं सम्पूर्णम्।